ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते प्रत्ययमालाप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। तत्र प्रत्ययानां माला इव अत्र भवति क्रियापदेषु इति कृत्वा प्रत्ययमाला इति प्रकरणम् अस्य नाम वर्तते। अत्र कानिचन वार्तिकानि पठितानि अस्माभिः। तत्र आदौ कण्डूयतेः सनि संज्ञोः इति प्रथमस्य इकाचः द्वित्वे प्राप्ते कण्ड्वादेस्तृतीयस्य इति वाच्यम् इत्युक्तम्। अतः कण्डूयिषति इति रूपं तत्र साधितम्। ततः क्यजन्तात् सन् नाम क्यजन्तात् सन्नन्तानां विशेषः दृष्टः। तत्र उक्तं यथेष्टं नामधातुषु ततश्च आद्यानां त्रयाणाम् अन्यतमस्य द्वित्वमित्यर्थः। अजादेस्त्वाद्येतरस्य अतः क्रमशः उदाहरणानि पुपुत्री यिषति पुतित्री यिषति पुत्री यीषति। अजादेः अशिश्वी यिषति अश्वी यीषति इति इमानि रूपाणि दृष्टानि। ततः नन्द्रासंयोगादयः इति निषेधः स्मारितः। नदराणां संयुक्तानाम् अचः परस्यैव द्वित्वनिषेधः इति। ततः उदाहृतम् इन्द्रियतेः सन् नाम इन्द्रिय इति क्यजन्तात् सन्। ततः द्रिशब्दयोः अन्यतरस्य द्वित्वम् इति। तर्हि द्रिशब्दस्य द्वित्वे सति अस्माभिः इन्दिद्रियीषति इत्यादीनि उदाहरणानि तत्र साधितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। नदराणामिति तेषां मध्ये आदिभूतादचः परस्यैव इत्यर्थः। इन्द्रियतेः सन् इति इन्द्रशब्दात् क्यजन्तात् सन् इत्यर्थः। द्रिशब्द ईशब्दयोरिति नकारस्य आदिभूतादचः परत्वान्न द्वित्वं दकारस्य तु आदिभूतादचः परत्वान्न द्वित्वनिषेधः इति भावः इति एतावत्पर्यन्तः व्याख्याभागश्च अस्माभिः गते पाठे पठितः। अयं तिङन्ते प्रत्ययमालाप्रकरणस्य प्रथमः पाठः अस्मत्क्रमे प्रवृत्तः अभूत्। अधुना तावत् तिङन्ते प्रत्ययमालाप्रकरणस्यास्य द्वितीयः पाठः अस्माकं क्रमे अत्र आरब्धः भवति। तत्र इन्द्रियतेः सनि द्रिशब्दस्य द्वित्वपक्षे तु रूपाणि उक्तानि। इदानीं यि शब्दस्य द्वित्वपक्षे रूपाणि वक्तव्यानि सन्ति। तथा चेत् तत्र धातुः इन्द्रियीष इति जायते। नाम क्यजन्तात् सन्नन्तः धातुः इन्द्रियीष इति जायते। अस्य रूपाणि वदामः। अत्र लटि रूपाणि आदौ वदामः। इन्द्रियीषति इन्द्रियीषतः इन्द्रियीषन्ति इन्द्रियीषसि इन्द्रियीषथः इन्द्रियीषथ इन्द्रियीषामि इन्द्रियीषावः इन्द्रियीषामः। ततः लिटि क्रीलिटि इन्द्रियीषाञ्चकार इन्द्रियीषाञ्चक्रतुः इन्द्रियीषाञ्चक्रुः इन्द्रियीषाञ्चकर्थ इन्द्रियीषाञ्चक्रतुः इन्द्रियीषाञ्चक्र इन्द्रियीषाञ्चकार इन्द्रियीषाञ्चक्र इन्द्रियीषाञ्चकृव इन्द्रियीषाञ्चकृम। भुविलिटि इन्द्रियीषां बभूव इन्द्रियीषां बभूवतुः इन्द्रियीषां बभूवुः इन्द्रियीषां बभूविथ इन्द्रियीषां बभूवथुः इन्द्रियीषां बभूव
इन्द्रियीषां बभूव इन्द्रियीषां बभूविव इन्द्रियीषां बभूविम असिडिटी इन्द्रियीषामास इन्द्रियीषामासतुः इन्द्रियीषामासुः इन्द्रियीषामासिथ इन्द्रियीषामासथुः इन्द्रियीषामास इन्द्रियीषामास इन्द्रियीषामासिव इन्द्रियीषामासिम लुटि इन्द्रियीषिता इन्द्रियीषितारु इन्द्रियीषितारः इन्द्रियीषितासि इन्द्रियीषितास्थः इन्द्रियीषितास्था इन्द्रियीषितास्मि इन्द्रियीषितास्वः इन्द्रियीषितास्मः लृटि इन्द्रियीषिष्यति इन्द्रियीषिष्यतः इन्द्रियीषिष्यन्ति इन्द्रियीषिष्यसि इन्द्रियीषिष्यथः इन्द्रियीषिष्यथ इन्द्रियीषिष्यामि इन्द्रियीषिष्यावः इन्द्रियीषिष्यामः लोटि इन्द्रियीषतु इन्द्रियीषतात् इन्द्रियीषताम् इन्द्रियीषन्तु इन्द्रियीष इन्द्रियीषत्तात् इन्द्रियीषत्तम् इन्द्रियीषत इन्द्रियीषाणि इन्द्रियीषाव इन्द्रियीषाम ततः लुङि आर्दादिनमाटश्च ऐन्द्रियीषत् ऐन्द्रियीषताम् ऐन्द्रियीषन् ऐन्द्रियीषः ऐन्द्रियीषतम् ऐन्द्रियीषत ऐन्द्रियीषम् ऐन्द्रियीषाव ऐन्द्रियीषाम विधिलिङि इन्द्रियीषेत् इन्द्रियीषेताम् इन्द्रियीषेयुः इन्द्रियीषेः इन्द्रियीषेतम् इन्द्रियीषेत इन्द्रियीषेयम् इन्द्रियीषेव इन्द्रियीषेम आशीलिङि इन्द्रियीष्यात् इन्द्रियीष्यात् इन्द्रियीष्यास्ताम् इन्द्रियीष्यासुः इन्द्रियीष्याः इन्द्रियीष्यास्तम् इन्द्रियीष्यास्ता इन्द्रियीष्यासम् इन्द्रियीष्यास्व इन्द्रियीष्यास्म ततः लुङि ऐन्द्रियीषीत् ऐन्द्रियीषीयास्ताम् ऐन्द्रियीषीरन् लुङि खलु ऐन्द्रियीषीत् ऐन्द्रियीषिष्टाम् ऐन्द्रियीषिषुः ऐन्द्रियीषीः ऐन्द्रियीषिष्टम् ऐन्द्रियीषिष्ट ऐन्द्रियीषिषम् ऐन्द्रियीषिष्व ऐन्द्रियीषिष्म ततः लृङि ऐन्द्रियीषिष्यत् ऐन्द्रियीषिष्यताम् ऐन्द्रियीषिष्यन् ऐन्द्रियीषिष्यः ऐन्द्रियीषिष्यतम् ऐन्द्रियीषिष्यत ऐन्द्रियीषिष्यम् ऐन्द्रियीषिष्याव ऐन्द्रियीषिष्याम इति इमानि रूपाणि अत्र भवन्ति अग्रे कथयति व्याख्याता चिचन्द्रीयीषति मूले उक्तं खलु चिचन्द्रीयीषति नन्द्रासंयोगादयः इत्येतदन्तर्गतत्वेनैव इदमस्ति तत्र यथेष्टन्नामधातुषु इत्यपि खलु अत्र सम्बध्यते तत्र हलादिः स्वीक्रियमाणः अस्ति अधुना तत्र कथयति व्याख्याता चन्द्रीयतेः सनि अर्थात् चन्द्रीयतिः कथं सिद्ध्यति नाम चन्द्रीय इति कथं सिद्ध्यति इति चेत् चन्द्रमात्मनः इच्छति इत्येतस्मिन् अर्थे एवं खलु चन्द्रीय इति क्यजन्तः नाम धातुः सम्पद्यते ततः सनि प्रथमैकाचः द्वित्वम् एवं खलु चन्द्रीय स इडागमः चन्द्रीय इस चन्द्रीयिष ततः प्रथमैकाचः द्वित्वे सति चिचन्द्रीयिष च अस्ति खलु प्रथमैकाच तस्य द्वित्वे हलादिशेषे इत्वे एवं खलु चिचन्द्रीयिष इति अत्र धातुः जायते नाम क्यजन्तात् सन्नन्तः धातुः जायते अस्य प्रथमैकाचः द्वित्वपक्षीयं रूपं पक्षीयाणि रूपाणि वयं वदामः तत्र लटि चिचन्द्रीयिषति चिचन्द्रीयिषतः चिचन्द्रीयिषन्ति अर्थः कः
चन्द्रमात्मनः इच्छति चन्द्रीयति, चन्द्रीयितुम् इच्छति चन्द्रीयिषति, एवं खलु, यतः क्यजन्तात् सन् अस्ति। अस्तु, प्रथमपुरुषस्य उक्तानि रूपाणि, मध्यमपुरुषे चिचन्द्री चन्द्रयितुम् आत्मनः इच्छति, ते तस्मिन् अर्थे चिचन्द्रीयिषति इति, न तु चिचन्द्रीयिषति। अस्तु अस्तु, मध्यमपुरुषे पुनः वदामि, चिचन्द्रीयिषति चिचन्द्रीयिषतः चिचन्द्रीयिषन्ति, चिचन्द्रीयिषसि चिचन्द्रीयिषतः चिचन्द्रीयिषथः, चिचन्द्रीयिषामि चिचन्द्रीयिषावः चिचन्द्रीयिषामः। समीचीनं। ततः लिटि चिचन्द्रीयिषाञ्चकार चिचन्द्रीयिषाञ्चक्रतुः चिचन्द्रीयिषाञ्चक्रुः, चिचन्द्रीयिषाञ्चकर्थ चिचन्द्रीयिषाञ्चक्रतुः चिचन्द्रीयिषाञ्चक्र, चिचन्द्रीयिषाञ्चकार चिचन्द्रीयिषाञ्चकर चिचन्द्रीयिषाञ्चकृव चिचन्द्रीयिषाञ्चकृम। भुविरिडि चिचन्द्रीयिषां बभूव चिचन्द्रीयिषां बभूवतुः चिचन्द्रीयिषां बभूवुः, चिचन्द्रीयिषां बभूविथ चिचन्द्रीयिषां बभूवथुः चिचन्द्रीयिषां बभूव, चिचन्द्रीयिषां बभूव चिचन्द्रीयिषां बभूविव चिचन्द्रीयिषां बभूविम। असिलिटि चिचन्द्रीयिषामास चिचन्द्रीयिषामासतुः चिचन्द्रीयिषामासुः, चिचन्द्रीयिषामासिथ चिचन्द्रीयिषामासथुः चिचन्द्रीयिषामास, चिचन्द्रीयिषामास चिचन्द्रीयिषामासिव चिचन्द्रीयिषामासिम। ततः लुटि चिचन्द्रीयिषिता चिचन्द्रीयिषितारु चिचन्द्रीयिषितारः, चिचन्द्रीयिषितासि चिचन्द्रीयिषितास्थः चिचन्द्रीयिषितास्थ, चिचन्द्रीयिषितास्मि चिचन्द्रीयिषितास्वः चिचन्द्रीयिषितास्मः। लृटि चिचन्द्रीयिषिष्यति चिचन्द्रीयिषिष्यतः चिचन्द्रीयिषिष्यन्ति, चिचन्द्रीयिषिष्यसि चिचन्द्रीयिषिष्यथः चिचन्द्रीयिषिष्यथ, चिचन्द्रीयिषिष्यामि चिचन्द्रीयिषिष्यावः चिचन्द्रीयिषिष्यामः। लोटि चिचन्द्रीयिषतु चिचन्द्रीयिषतात् चिचन्द्रीयिषतां चिचन्द्रीयिषन्तु, चिचन्द्रीयिष चिचन्द्रीयिषतात् चिचन्द्रीयिषतं चिचन्द्रीयिषत, चिचन्द्रीयिषाणि चिचन्द्रीयिषाव चिचन्द्रीयिषाम। समीचीनं। ततः लङि अचिचन्द्रीयिषत् अचिचन्द्रीयिषताम् अचिचन्द्रीयिषन्, अचिचन्द्रीयिषः अचिचन्द्रीयिषतम् अचिचन्द्रीयिषत, अचिचन्द्रीयिषम् अचिचन्द्रीयिषाव अचिचन्द्रीयिषाम। सम्यक्। विधिलिङि चिचन्द्रीयिषेत् चिचन्द्रीयिषेतां चिचन्द्रीयिषेयुः, चिचन्द्रीयिषेः चिचन्द्रीयिषेतं चिचन्द्रीयिषेत, चिचन्द्रीयिषेयं चिचन्द्रीयिषेव चिचन्द्रीयिषेम। आश्रितिङि चिचन्द्रीयिष्यात् चिचन्द्रीयिष्यास्तान् चिचन्द्रीयिष्यासुः, चिचन्द्रीयिष्याः चिचन्द्रीयिष्यास्तन् चिचन्द्रीयिष्यास्त, चिचन्द्रीयिष्यासं चिचन्द्रीयिष्यास्व चिचन्द्रीयिष्यास्म। लुङि अचिचन्द्रीयिषीत् अचिचन्द्रीयिषिष्टाम् अचिचन्द्रीयिषिषुः, अचिचन्द्रीयिषीः अचिचन्द्रीयिषिष्टम् अचिचन्द्रीयिषिष्ट, अचिचन्द्रीयिषिषम् अचिचन्द्रीयिषिष्व अचिचन्द्रीयिषिष्म। लृङ्लकारे अचिचन्द्रीयिषिष्यत् अचिचन्द्रीयिषिष्यताम् अचिचन्द्रीयिषिष्यन्, अचिचन्द्रीयिषिष्यः अचिचन्द्रीयिषिष्यतम् अचिचन्द्रीयिषिष्यत, अचिचन्द्रीयिषिष्यम् अचिचन्द्रीयिषिष्याव अचिचन्द्रीयिषिष्याम। समीचीनम्। अग्रे मूले अस्ति चन्दीद्रीयिषति, चन्दीद्रीयिषति। व्याख्याता च कथयति चन्दीद्रीयिषति इति कथयति द्वितीयस्यैकाचः इति द्वित्वम्, एवं खलु। अग्रे च कथयति नन्द्रासंयोगादेः नकारस्य न द्वित्वम् इति माधवः। आदिभूतादचः परेषां नदराणां न द्वित्वम् इत्येव भाष्यसम्मतम्। नाम आदिभूतात् अचः इत्यस्य द्वित्वं भवति, आदिभूतः अच यदि नास्ति ततः परतः यदि तेषां तु द्वित्वं भवति एव इति भाष्यसम्मतं। कथयति अत्र नकारस्यापि द्वित्वम् इत्येव युक्तं, नकारस्यापि द्वित्वं भवत्येव इति, न्द्रि इति। परन्तु तत्र
चन्द्रीय इष चन्द्रीयिष चन्द्रीयिष इति खलु भवति एवमेव चन्द्रीयिष इति भवति खलु। तर्हि द्वितीयस्य एकाचः द्वित्वे सति ओहो एवमेव आदिभूतः अत्र नास्ति खलु। आदिभूतः तु अत्र तन्नाम चकारः अस्ति। पूर्वं तु अस्माभिः पुपुत्री ईषति इति पठितं खलु। नैव इन्द्री ईषति एवमेव सत्यं। तत्र इन्द्री ईषति इत्यत्र आदिभूतः अचेव अस्ति। अत्र तु आदिभूतः अच् नास्ति। अतः नकारो द्वित्वकोटौ प्रविशति इति भावः। एवं खलु। तथा चेत् इन्द्रीयिषति इन्द्रीयिष इत्यवस्थायां इन्द्री इत्यस्य द्वित्वं भवति। अतः इन्द्रीद्रीयिषति इत्यस्ति खलु। तथा चेत् किमुच्यमानमस्ति नाम प्रकृते एकं तु द्वितीयस्य एकाचः द्वित्वपक्षे इदं चिन्त्यमानमस्ति खलु। रूपमस्ति चन्दीद्रीयिषति। व्याख्याता कथयति पुनः पश्यामः। ततः द्वितीयस्य एकाचः द्वित्वं नन्द्राः इति नकारस्य न द्वित्वमिति माधवः नाम नकारस्य द्वित्वं न भवति। एवं खलु। आदिभूतादचः परेषां नदराणाम् इति द्वित्वं नदराणां द्वित्वम् इत्येव भाष्ये सम्मतम्। अत्र नकारस्यापि द्वित्वम् इत्येव युक्तम्। अस्तु नकारस्य द्वित्वं यदि अस्ति तर्हि अस्माकं स्थितिः का अस्ति नाम व्याख्यातुः मतानुसारं पश्यामः। चन्द्रीयिष इति खलु अस्ति। तर्हि द्वितीयः एकाचकः इन्द्री इति स्यात् खलु। तथा चेत् नकारस्यापि द्वित्वं स्यात् यदि तर्हि मूले चन्द्रीन्द्रीयिषति इति खलु स्यात्। अतः व्याख्यातुः पन्थाः मूले अपि आश्रितः वर्तते इति न दृश्यते खलु। मूले तु द्वितीय एकाचत्वेन द्री इत्येव स्वीकृतः वर्तते। तस्यैव द्वित्वं दृश्यमानम् अस्ति। अतएव चन् इति पृथक् अस्ति। द्रीयिषति पुनः ह्रस्वः भवति चन्दीद्रीयिषति। अतः व्याख्याता यद् व्याख्यातं तद् भाष्ये अथवा शेखरादिषु क्वचित् अस्ति वा न वा इति उद्ग्रन्थः द्रष्टव्यः। सद्यः तु वयं द्री इत्येतमेव द्वितीयम् एकासमुदायं मत्वा तस्यैव द्वित्वं कृत्वा चन्दीद्रीयिषति इत्यादीनि रूपाणि साधयन्तः अथवा वदन्तः स्मः। तर्हि एवं चेत् द्वितीय एकाचपक्षे कः धातुः भवति चन्दीद्रीयिष इति धातुः जायते। अस्य रूपाणि वदामः। लटि चन्दीद्रीयिषति चन्दीद्रीयिषतः चन्दीद्रीयिषन्ति चन्दीद्रीयिषसि चन्दीद्रीयिषतः इषथः चन्दीद्रीयिषथ चन्दीद्रीयिषामि चन्दीद्रीयिषावः चन्दीद्रीयिषामः। ततः लिटि तत्रापि क्रीलिटि चन्दीद्रीयिषाञ्चकार चन्दीद्रीयिषाञ्चक्रतुः चन्दीद्रीयिषाञ्चक्रुः चन्दीद्रीयिषाञ्चक्रथ चन्दीद्रीयिषाञ्चक्रथुः चन्दीद्रीयिषाञ्चक्र चन्दीद्रीयिषाञ्चकार चन्दीद्रीयिषाञ्चकर चन्दीद्रीयिषाञ्चकृव चन्दीद्रीयिषाञ्चकृम। ततः भूलिटि चन्दीद्रीयिषां बभूव चन्दीद्रीयिषां बभूवतुः चन्दीद्रीयिषां बभूवुः चन्दीद्रीयिषां बभूविथ चन्दीद्रीयिषां बभूवथुः चन्दीद्रीयिषां बभूव चन्दीद्रीयिषां बभूव चन्दीद्रीयिषां बभूविव चन्दीद्रीयिषां बभूविम। असिरिटि चन्दीद्रीयिषामास चन्दीद्रीयिषामासतुः चन्दीद्रीयिषामासुः चन्दीद्रीयिषामासिथ चन्दीद्रीयिषामासथुः चन्दीद्रीयिषामास चन्दीद्रीयिषामास चन्दीद्रीयिषामासिव चन्दीद्रीयिषामासिमलुटि चन्दीद्रीयिषिता चन्दीद्रीयिषितारौ चन्दीद्रीयिषितारः चन्दीद्रीयिषितासि चन्दीद्रीयिषितास्थः चन्दीद्रीयिषितास्थः चन्दीद्रीयिषितास्मि चन्दीद्रीयिषितास्वः चन्दीद्रीयिषितास्मः।
लृटि चन्दिद्रीयिषिष्यति चन्दिद्रीयिषिष्यतः चन्दिद्रीयिषिष्यन्ति चन्दिद्रीयिषिष्यसि चन्दिद्रीयिषिष्यतः चन्दिद्रीयिषिष्यथः चन्दिद्रीयिषिष्यामि चन्दिद्रीयिषिष्यावः चन्दिद्रीयिषिष्यामः लोटि चन्दिद्रीयिषतु चन्दिद्रीयिषतात् चन्दिद्रीयिषतां चन्दिद्रीयिषन्तु चन्दिद्रीयिष चन्दिद्रीयिषतात् चन्दिद्रीयिषतं चन्दिद्रीयिषत चन्दिद्रीयिषाणि चन्दिद्रीयिषाव चन्दिद्रीयिषाम लङि अचन्दिद्रीयिषत् अचन्दिद्रीयिषताम् अचन्दिद्रीयिषन् अचन्दिद्रीयिषः अचन्दिद्रीयिषतम् अचन्दिद्रीयिषत अचन्दिद्रीयिषम् अचन्दिद्रीयिषाव अचन्दिद्रीयिषाम विधिलिङि चन्दिद्रीयिषेत् चन्दिद्रीयिषेतां चन्दिद्रीयिषेयुः चन्दिद्रीयिषेः चन्दिद्रीयिषेतं चन्दिद्रीयिषेत चन्दिद्रीयिषेयं चन्दिद्रीयिषेव चन्दिद्रीयिषेम ततः आशिलिङि चन्दिद्रीयिष्यात् चन्दिद्रीयिष्यास्तान् चन्दिद्रीयिष्यासुः चन्दिद्रीयिष्याः चन्दिद्रीयिष्यासं चन्दिद्रीयिष्यास्व चन्दिद्रीयिष्यासं चन्दिद्रीयिष्यास्व चन्दिद्रीयिष्यास्म क्षन्तव्यः लुङि अचन्दिद्रीयिषीत् अचन्दिद्रीयिषिष्टाम् अचन्दिद्रीयिषिषुः अचन्दिद्रीयिषीः अचन्दिद्रीयिषिष्टम् अचन्दिद्रीयिषिष्ट अचन्दिद्रीयिषम् अचन्दिद्रीयिषिष्वम् अचन्दिद्रीयिषिष्व अचन्दिद्रीयिषिष्म लृङि अचन्दिद्रीयिषिष्यत् अचन्दिद्रीयिषिष्यताम् अचन्दिद्रीयिषिष्यन् अचन्दिद्रीयिषिष्यः अचन्दिद्रीयिषिष्यतम् अचन्दिद्रीयिषिष्यत अचन्दिद्रीयिषिष्यम् अचन्दिद्रीयिषिष्याव अचन्दिद्रीयिषिष्याम इमानि अत्र रूपाणि भवन्ति समीचीनम् अधुना अग्रे तृतीयमपि रूपम् अस्ति चन्द्रीयिषति इति वा तथा न स्यात् मूले कश्चन दोषः जातः अस्ति लेखने व्याख्याता सम्यक् लिखन् अस्ति पश्यन्तु चन्द्रीयीषति नाम तृतीयैकाचः द्वित्वम् अतः मूले तत्र एकः यकारः एकः यि इति शब्दः अतिरिक्तः योजनीयः सम्यक् अतः चन्द्रीयि इति नाम तृतीयः एकाचयः अस्ति तस्य द्वित्वस्य सति चन्द्रीयीष इति क्यजन्तात् सन्नन्तः धातुः अस्मिन् पक्षे सिद्धः भवति अस्य रूपाणि वदामः तत्र लटि चन्द्रीयीषति चन्द्रीयीषतः चन्द्रीयीषन्ति चन्द्रीयीषसि चन्द्रीयीषथः चन्द्रीयीषथ चन्द्रीयीषामि चन्द्रीयीषावः चन्द्रीयीषामः लिटि तत्रापि क्रीलिटि चन्द्रीयीषाञ्चकार चन्द्रीयीषाञ्चक्रतुः चन्द्रीयीषाञ्चक्रुः चन्द्रीयीषाञ्चकर्थ चन्द्रीयीषाञ्चक्रतुः चन्द्रीयीषाञ्चकार क्षन्तव्यः चक्र उत्तमपुरुषे चन्द्रीयीषाञ्चकार चन्द्रीयीषाञ्चकर चन्द्रीयीषाञ्चकृव चन्द्रीयीषाञ्चकृम भुविलिटि चन्द्रीयीषां बभूव चन्द्रीयीषां बभूवतुः चन्द्रीयीषां बभूवुः चन्द्रीयीषां बभूविथ चन्द्रीयीषां बभूवथुः चन्द्रीयीषां बभूव चन्द्रीयीषां बभूव चन्द्रीयीषां बभूविव चन्द्रीयीषां बभूविम असिलिटि चन्द्रीयीषामास चन्द्रीयीषामासतुः चन्द्रीयीषामासुः चन्द्रीयीषामासिथ चन्द्रीयीषामासतुः चन्द्रीयीषामास चन्द्रीयीषामास चन्द्रीयीषामासिव चन्द्रीयीषामासिम लुटि चन्द्रीयीषिता चन्द्रीयीषितारौ चन्द्रीयीषितारः चन्द्रीयीषितासि चन्द्रीयीषितास्थः चन्द्रीयीषितास्था चन्द्रीयीषितास्मि चन्द्रीयीषितास्वः चन्द्रीयीषितास्मः लृटि चन्द्रीयीषिष्यति चन्द्रीयीषिष्यतः चन्द्रीयीषिष्यन्ति चन्द्रीयीषिष्यसि चन्द्रीयीषिष्यथः चन्द्रीयीषिष्यथ चन्द्रीयीषिष्यामि चन्द्रीयीषिष्यावः चन्द्रीयीषिष्यामः लोटि चन्द्रीयीषतु चन्द्रीयीषतात् चन्द्रीयीषतां चन्द्रीयीषन्तु चन्द्रीयीषत चन्द्रीयीषा
चंद्री ईश चंद्री ईशतात चंद्री ईशतं चंद्री ईशता चंद्री ईशाणि चंद्री ईशाव चंद्री ईशाम लुङि अचंद्री ईशत् अचंद्री ईश क्षन्तभल्लङि अचंद्री ईशत् अचंद्री ईशताम् अचंद्री ईशन् अचंद्री ईशः अचंद्री ईशतम् अचंद्री ईशता अचंद्री ईशम् अचंद्री ईशाव अचंद्री ईशाम विधिलिङि चंद्री ईशेत् चंद्री ईशेताम् चंद्री ईशेरन् चंद्री ईशेत् चंद्री ईशेताम् चंद्री ईशेयुः चंद्री ईशेः चंद्री ईशेतं चंद्री ईशेत चंद्री ईशेयं चंद्री ईशेव चंद्री ईशेम आश्रिलिङ्गि चंद्री ईश्या चंद्री ईश्यास्तान् चंद्री ईश्यासुः चंद्री ईश्याः चंद्री ईश्यास्तं चंद्री ईश्यास्ता चंद्री ईश्यासं चंद्री ईश्यास्व चंद्री ईश्यास्म ततः लुङि अचंद्री ईशीत् अचंद्री ईशिष्टाम् अचंद्री ईशिशुः अचंद्री ईशीः अचंद्री ईशिष्टम् अचंद्री ईशिष्टा अचंद्री ईशिषम् अचंद्री ईशिष्व अचंद्री ईशिष्म लृङि अचंद्री ईशिष्यत् अचंद्री ईशिष्यताम् अचंद्री ईशिष्यन् अचंद्री ईशिष्यः अचंद्री ईशिष्यतम् अचंद्री ईशिष्यत अचंद्री ईशिष्यम् अचंद्री ईशिष्याव अचंद्री ईशिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे कः विचारः अस्ति इति पश्यामः। प्रियम् आख्यातुम् आचक्षाणं प्रेरयितुं वा इच्छति पिप्राययिषति पिप्रापयिषति इति एकं रूपं प्रापिपयिषति इति अपरं रूपं प्रापयिष्यति इति च अपरं रूपं भवति। अस्तु किं किम् उक्तं प्रियम् आख्यातुम् आचक्षाणं प्रेरयितुं वा इच्छति प्रियम् आख्यातुम् अथवा आचक्षाणं प्रेरयितुं वा इच्छति व्याख्याता कथयति पश्यन्तु प्रियमिति प्रियम् आख्यातुम् इच्छति इत्यर्थे तत्क्रोधाचष्टे ण्यन्तात् सनि एवं खलु प्रिय णिच् सन् इति प्रिय इ इस णाविष्ठवत्वात् प्रियशब्दस्य प्रियस्थिर इति प्रादेशे वृद्धौ प्र इ इस इति स्थितिः जाता खलु वृद्धौ प्रा इ इस पुकि प्रापि इस कथ्यते णिचः गुणे गुणायादेशयोः प्रापे इस प्रापय इस प्रापयिस षत्वे प्रापयिष तदेव कथ्यते प्रापयिष इत्येव सन्नन्तम् सम्यक् इति तु प्रियम् आख्यातुम् इच्छति इत्यर्थे। इदानीम् अग्रे कथ्यते प्रियम् आचक्षाणं प्रेरयितुम् इच्छति इत्यर्थे तु प्रापि प्रापि कथं सिद्धमिति ज्ञायते खलु इति ण्यन्ताद् उक्तात् हेतुमण्णौ प्रापि इ तदन्तात् सनि प्रापि इ स इति प्रापि इ इस द्वितीयमणिचमाश्रित्य प्रथमणिचोः लोपे द्वितीयणिचः गुणायावादेशयोः प्रापयिष इत्येव सन्नन्तम् उभयतः अपि प्रापयिष इति सन्नन्तं रूपं लभ्यते इति भावः। सम्यक् तर्हि ण्यन्तात् सन्नन्तम् अस्ति एतत् कथयति तत्र यथेष्टं नामधातुषु इत्याद्यानां त्रयाणाम् एकाचाम् एकैकस्य द्वित्वे पिप्रापयिषति इत्यादिरूपत्रयमित्यर्थः। सम्यक् क्रमशः रूपाणि वदामः। आदौ प्रथमस्यैकाचः द्वित्वपक्षे पिप्रापयिष इति सन्नन्तः धातुः भवति अस्मिन् पक्षे रूपाणि वदामः। सम्यक् तर्हि पिप्रापयिषति एवं खलु पिप्रापयिषति एवं रूपाणि वदामः। पिप्रापयिष लटि पिप्रापयिषति पिप्रापयिषतः पिप्रापयिषन्ति पिप्रापयिषति पिप्रापयिषथः पिप्रापयिषतः पिप्रापयिषामि पिप्रापयिषावः पिप्रापयिषामः। सम्यक् लिटि क्रीडिटि पिप्रापयाञ्चकार पिप्रापयाञ्चक्रतुः पिप्रापयाञ्चक्रुः पिप्रापयाञ्चक्रथ पिप्रापयाञ्चक्रतुः पिप्रापयाञ्चक्र पिप्रा नैव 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 दोषः जातः। पुनः लिटि पिप्रापयिषति पिप्रापयिषतः इत्यादीनि साधितानि खलु आम् लटि लिटि
क्रीडिति पिप्रापयिषाञ्चकार एवम् इत्यादीनि रूपाणि। पिप्रापयिषाञ्चकार, पिप्रापयिषाञ्चक्रुतुः, पिप्रापयिषाञ्चक्रुः, पिप्रापयिषाञ्चकर्थ, पिप्रापयिषाञ्चक्रतुः, पिप्रापयिषाञ्चक्र, पिप्रापयिषाञ्चकार, पिप्रापयिषाञ्चकर, पिप्रापयिषाञ्चकृप, पिप्रापयिषाञ्चकृम भुविलिटि। पिप्रापयिषां बभूव, पिप्रापयिषां बभूवतुः, पिप्रापयिषां बभूवुः, पिप्रापयिषां बभूविथ, पिप्रापयिषां बभूवथुः, पिप्रापयिषां बभूव, पिप्रापयिषां बभूव, पिप्रापयिषां बभूविव, पिप्रापयिषां बभूविम। ततः असिरिटि पिप्रापयिषामास, पिप्रापयिषामासतुः, पिप्रापयिषामासुः, पिप्रापयिषामासिथ, पिप्रापयिषामासथुः, पिप्रापयिषामास, पिप्रापयिषामास, पिप्रापयिषामासिव, पिप्रापयिषामासिम लुटि। पिप्रापयिषिता, पिप्रापयिषितारौ, पिप्रापयिषितारः, पिप्रापयिषितासि, पिप्रापयिषितास्थः, पिप्रापयिषितास्थ, पिप्रापयिषितास्मि, पिप्रापयिषितास्वः, पिप्रापयिषितास्मः लृटि। पिप्रापयिषिष्यति, पिप्रापयिषिष्यतः, पिप्रापयिषिष्यन्ति, पिप्रापयिषिष्यसि, पिप्रापयिषिष्यत्थः, पिप्रापयिषिष्यथ, पिप्रापयिषिष्यामि, पिप्रापयिषिष्यावः, पिप्रापयिषिष्यामः लोटि। पिप्रापयिषतु, पिप्रापयिषतात्, पिप्रापयिषतां, पिप्रापयिषन्तु, पिप्रापयिषः नैव पिप्रापयिष, पिप्रापयिषतात्, पिप्रापयिषतां, पिप्रापयिषत, पिप्रापयिषाणि, पिप्रापयिषाव, पिप्रापयिषाम लङि। अपिप्रापयिषत्, अपिप्रापयिषताम्, अपिप्रापयिषन्, अपिप्रापयिषः, अपिप्रापयिषतम्, अपिप्रापयिषत, अपिप्रापयिषम्, अपिप्रापयिषाव, अपिप्रापयिषाम विधिलिङि। पिप्रापयिषेत्, पिप्रापयिषेतां, पिप्रापयिषेयुः, पिप्रापयिषेः, पिप्रापयिषेतं, पिप्रापयिषेत, पिप्रापयिषेयं, पिप्रापयिषेप, पिप्रापयिष्येम आशीलिङि। पिप्रापयिष्यात्, पिप्रापयिष्यास्तां, पिप्रापयिष्यासुः, पिप्रापयिष्याः, पिप्रापयिष्यास्तं, पिप्रापयिष्यास्त, पिप्रापयिष्यासं, पिप्रापयिष्यास्व, पिप्रापयिष्यास्म। ततः लुङि। अपिप्रापयिषीत्, अपिप्रापयिषिष्टाम्, अपिप्रापयिषिषुः, अपिप्रापयिषीः, अपिप्रापयिषिष्टम्, अपिप्रापयिषिष्ट, अपिप्रापयिषिषम्, अपिप्रापयिषिष्व, अपिप्रापयिषिष्म लृङि। अपिप्रापयिषिष्यत्, अपिप्रापयिषिष्यताम्, अपिप्रापयिषिष्यन्, अपिप्रापयिषिष्यः, अपिप्रापयिषिष्यतम्, अपिप्रापयिषिष्यत, अपिप्रापयिषिष्यम्, अपिप्रापयिषिष्याव, अपिप्रापयिषिष्याम। ततः अग्रे रूपं मूले दत्तमस्ति प्रापिपयिषति नाम एतद् द्वितीयस्य एकाचः द्वित्वपक्षे अभ्यासादिकार्यं कृत्वा इदं रूपं भवति। सम्यक्। अत्र धातुः प्रापिपयिष इति जायते। अस्य रूपाणि वदामः। प्रापिपयिषति, प्रापिपयिषतः, प्रापिपयिषन्ति, प्रापिपयिषसि, प्रापिपयिषथः, प्रापिपयिषथ, प्रापिपयिषामि, प्रापिपयिषावः, प्रापिपयिषामः लिटि क्रीडिटि। प्रापिपयिषाञ्चकार, प्रापिपयिषाञ्चक्रतुः, प्रापिपयिषाञ्चक्रुः, प्रापिपयिषाञ्चकर्थ, प्रापिपयिषाञ्चक्रतुः, प्रापिपयिषाञ्चक्र, प्रापिपयिषाञ्चकार, प्रापिपयिषाञ्चक्र, प्रापिपयिषाञ्चकृप, प्रापिपयिषाञ्चकृम भुविलिटि। प्रापिपयिषां बभूव, प्रापिपयिषां बभूवतुः, प्रापिपयिषां बभूवुः, प्रापिपयिषां बभूविध, प्रापिपयिषां बभूवथुः, प्रापिपयिषां बभूव, प्रापिपयिषां बभूव, प्रापिपयिषां बभूविव, प्रापिपयिषां बभूविम असिलिटि। प्रापिपयिषामास, प्रापिपयिषामासतुः, प्रापिपयिषामासुः, प्रापिपयिषामासिथ, प्रापिपयिषामासथुः, प्रापिपयिषामास, प्रापिपयिषामास, प्रापिपयिषामासिव, प्रापिपयिषामासिम लुटि। प्रापिपयिषिता, प्रापिपयिषितारौ, प्रापिपयिषितारः, प्रापिपयिषितासि, प्रापिपयिषितास्थः, प्रापिपयिषितास्थ, प्रापिपयिषितास्मि, प्रापिपयिषितास्वः, प्रापिपयिषितास्मः लृटि। प्रापिपयिषिष्यति, प्रापिपयिषिष्यतः, प्रापिपयिषिष्यन्ति, प्रापिपयिषिष्यसि, प्रापिपयिषिष्यथः, प्रापिपयिषिष्यथ, प्रापिपयिषिष्यामि, प्रापिपयिषिष्यावः, प्रापिपयिषिष्यामः लोटि।
प्रापिपयिषतु प्रापिपयिषत्तात् प्रापिपयिषतां प्रापिपयिषन्तु प्रापिपयिषत्तात् प्रापिपयिषतां प्रापिपयिषतं प्रापिपयिषत्ता प्रापिपयिषाणि प्रापिपयिषाव प्रापिपयिषाम लङि अप्रापिपयिषत् अप्रापिपयिषताम् अप्रापिपयिषन् अप्रापिपयिषः अप्रापिपयिषतम् अप्रापिपयिषत अप्रापिपयिषम् अप्रापिपयिषाव अप्रापिपयिषाम विधिलिङि तत्र प्रापिपयिषेत् प्रापिपयिषेतां प्रापिपयिषेयुः प्रापिपयिषेः प्रापिपयिषेतं प्रापिपयिषेत प्रापिपयिषेयं प्रापिपयिषेव प्रापिपयिषेम आशिलिङि प्रापिपयिष्यात् प्रापिपयिष्यास्तां प्रापिपयिष्यासुः प्रापिपयिष्याः प्रापिपयिष्यास्तं प्रापिपयिष्यास्त प्रापिपयिष्यासं प्रापिपयिष्यास्व प्रापिपयिष्यास्म ततः लृङि अप्रापिपयिषीत् अप्रापिपयिशिष्टाम् लुङि अप्रापिपयिषीत् अप्रापिपयिशिष्टाम् अप्रापिपयिशिशुः अप्रापिपयिषीः अप्रापिपयिशिष्टम् अप्रापिपयिशिष्ट अप्रापिपयिशिषम् अप्रापिपयिशिष्व अप्रापिपयिशिष्म ततः लृङि अप्रापिपयिशिष्यत् अप्रापिपयिशिष्यताम् अप्रापिपयिशिष्यन् अप्रापिपयिशिष्यः अप्रापिपयिशिष्यतम् अप्रापिपयिशिष्यत अप्रापिपयिशिष्यम् अप्रापिपयिशिष्याव अप्रापिपयिशिष्याम समीचीनम् इदानीम् अग्रे अस्ति मूले प्रापयीषति इति तृतीयस्य एकाचः द्वित्वपक्षे यतः यथेष्टन्नामधातुषु इत्युक्तं खलु अतः तृतीयस्य एकाचपक्षे अत्र प्रापयीष इति सन्नन्तः नाम ण्यन्तात् सन्नन्तः अयं धातुः सिद्धः भवति अस्य रूपाणि वदामः प्रापयीषति प्रापयीषतः प्रापयीषन्ति प्रापयीषसि प्रापयीषथः प्रापयीषथ प्रापयीषामि प्रापयीषावः प्रापयीषामः इति लिटि तत्रापि क्रीलिटि प्रापयीषाञ्चकार प्रापयीषाञ्चकृतुः प्रापयीषाञ्चक्रुः प्रापयीषाञ्चकर्थ प्रापयीषाञ्चकृतुः प्रापयीषाञ्चक्र प्रापयीषाञ्चकार प्रापयीषाञ्चकर प्रापयीषाञ्चकृव प्रापयीषाञ्चकृम भुविलिटि प्रापयीषां बभूव प्रापयीषां बभूवतुः प्रापयीषां बभूवुः प्रापयीषां बभूविथ प्रापयीषां बभूवतुः प्रापयीषां बभूव प्रापयीषां बभूव प्रापयीषां बभूविव प्रापयीषां बभूविम असिरिटि प्रापयीषामास प्रापयीषामासतुः प्रापयीषामासुः प्रापयीषामासिथ प्रापयीषामासथुः प्रापयीषामास प्रापयीषामास प्रापयीषामासिव प्रापयीषामासिम लुटि तत्रापि आम् वदामः प्रापयीषिता प्रापयीषितारौ प्रापयीषितारः प्रापयीषितासि प्रापयीषितास्थः प्रापयीषितास्थ प्रापयीषितास्मि प्रापयीषितास्वः प्रापयीषितास्मः लृटि प्रापयीषिष्यति प्रापयीषिष्यतः प्रापयीषिष्यन्ति प्रापयीषिष्यसि प्रापयीषिष्यथः प्रापयीषिष्यथ प्रापयीषिष्यामि प्रापयीषिष्यावः प्रापयीषिष्यामः ततः लोटि प्रापयीषतु प्रापयीषतात् प्रापयीषतां प्रापयीषन्तु प्रापयीषतात् प्रापयीषतं प्रापयीषत प्रापयीषाणि प्रापयीषाव प्रापयीषाम लङि अप्रापयीषत् अप्रापयीषताम् अप्रापयीषन् अप्रापयीषः अप्रापयीषतम् अप्रापयीषत अप्रापयीषम् अप्रापयीषाव अप्रापयीषाम विधिनि प्रापयीषेत् प्रापयीषेतां प्रापयीषेयुः प्रापयीषेः प्रापयीषेतं प्रापयीषेत प्रापयीषेयं प्रापयीषेव प्रापयीषेम ततः आशीलिङि प्रापयीष्यात् प्रापयीष्यास्तां प्रापयीष्यासुः प्रापयीष्याः प्रापयीष्यास्तं प्रापयीष्यास्त प्रापयीष्यासं प्रापयीष्यास्व प्रापयीष्यास्म लुङि अप्रापयीषीत् अप्रापयीशिष्टाम् अप्रापयीशिशुः
अप्रापयीषीः अप्रापयीशिष्टम् अप्रापयीशिष्ट अप्रापयीशिष् अप्रापयीशिषि अप्रापयीशिषम् अप्रापयीशिष्व अप्रापयीशिष्म इति लुङि। अधुना लृङि अप्रापयीशिष्यत् अप्रापयीशिष्यताम् अप्रापयीशिष्यन् अप्रापयीशिष्यः अप्रापयीशिष्यतम् अप्रापयीशिष्यत अप्रापयीशिष्यम् अप्रापयीशिष्याव अप्रापयीशिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे कः विशेषः उच्यमानः अस्ति पश्यामः। उरुं विवारयिषति इत्यादिकं मूले उक्तमस्ति खलु, व्याख्याता कथयति। उरुम् इति नाम उरुम् आख्यातुम् आचक्षाणं प्रेरयितुं वा इच्छति इत्यर्थे उरुशब्दात् आचष्टे इत्यर्थे णिचि प्रियस्थिरस्फिरोरुम् इति वरादेशे नाम वर इति आदेशे उपधः वृद्धौ वारि इति णन्तात् सनि इटि णिचः गुणायादेशयोः षत्वे वारयिषेति सन्नन्तम् एवं खलु। अग्रे माधवमते वृद्ध्यङ्गिकारात् वारि इत्यस्मात् हेतुमण्यन्तात् सनि इति प्रथमणेर्लोपे षत्वे वारयिष इत्येव रूपं नाम रूपभेदः न भवति। माधवमतमपि पुरस्कृत्य यदि वयं पश्यामः तर्हि इति भावः। तत्र यथेष्टं नामधातुषु इत्येकैकस्य एकाचः द्वित्वे वारयिषतीत्यादिरूपत्रयमित्यर्थः। समीचीनम्। अत्रापि रूपाणि वदामः, ततः एव अग्रे गच्छामः। तर्हि प्रथमस्य एकाचपक्षे विवारयिष इति धातुः भवति, अस्य रूपं वदामः, अस्य रूपाणि वदामः। तत्र लटि विवारयिषति विवारयिषतः विवारयिषन्ति विवारयिषसि विवारयिषथः विवारयिषथः विवारयिषामि विवारयिषावः विवारयिषामः। ततः लिटि तत्रापि क्री लिटि विवारयिषाञ्चकार विवारयिषाञ्चक्रतुः विवारयिषाञ्चक्रुः विवारयिषाञ्चकर्थः विवारयिषाञ्चक्रतुः विवारयिषाञ्चक्र विवारयिषाञ्चकार विवारयिषाञ्चक्र विवारयिषाञ्चकृम चकृव विवारयिषाञ्चकृम। भुविलिटि विवारयिषां बभूव विवारयिषां बभूवतुः विवारयिषां बभूवुः विवारयिषां बभूविध विवारयिषां बभूवतुः विवारयिषां बभूव विवारयिषां बभूव विवारयिषां बभूविव विवारयिषां बभूविम। असिलिटि विवारयिषामासा विवारयिषामासतुः विवारयिषामासुः विवारयिषामासिथ विवारयिषामासथुः विवारयिषामास विवारयिषामास विवारयिषामासिव विवारयिषामासिम। ततः लुटि विवारयिषिता विवारयिषितारौ विवारयिषितारः विवारयिषितासि विवारयिषितास्तः विवारयिषितास्थ विवारयिषितास्मि विवारयिषितास्वः विवारयिषितास्मः। लृटि विवारयिषिष्यति विवारयिषिष्यतः विवारयिषिष्यन्ति विवारयिषिष्यसि विवारयिषिष्यथः विवारयिषिष्यथ विवारयिषिष्यामि विवारयिषिष्यावः विवारयिषिष्यामः। लोटि विवारयिषतु विवारयिषतात् विवारयिषतां विवारयिषन्तु विवारयिष विवारयिषतात् विवारयिषतं विवारयिषत विवारयिषाणि विवारयिषाव विवारयिषाम। लङि अविवारयिषत् अविवारयिषताम् अविवारयिषन् अविवारयिषः अविवारयिषतम् अविवारयिषत अविवारयिषम् अविवारयिषाव अविवारयिषाम। विधिनिङि विवारयिषेत् विवारयिषेतां विवारयिषेयुः विवारयिषेः विवारयिषेतं विवारयिषेत विवारयिषेयं विवारयिषेव विवारयिषेम। आशिलिङि विवारयिष्यात् विवारयिष्यास्तां विवारयिष्यासुः विवारयिष्याः विवारयिष्यास्तं विवारयिष्यास्त विवारयिष्यासं विवारयिष्यास्व विवारयिष्यास्म। ततः लुङि अविवारयिषीत् अविवारयिषिष्टाम् अविवारयिषिषुः अविवारयिषीः अविवारयिषिष्टम् अविवारयिषिष्ट अविवारयिषिषम् अविवारयिषिष्व अविवारयिषिष्म। लृङि अविवारयिषिष्यत् अविवारयिषिष्यताम् अविवारयिषिष्यन् अविवारयिषिष्यः अविवारयिषिष्यतम् अविवारयिषिष्यत अविवारयिषिष्यम् अविवारयिषिष्याव अविवारयिषिष्याम। समीचीनम्।
इदानीं द्वितीयस्य एकाचः रि इत्येतस्य द्वित्वपक्षे वारिरयिष इति भवति धातुः, तस्य रूपम् एकं दत्तमस्ति मूले। वारिरयिषति रूपाणि वदामः। लटि वारिरयिषति, वारिरयिषतः, वारिरयिषन्ति, वारिरयिषसि, वारिरयिषथः, वारिरयिषथः, वारिरयिषामि, वारिरयिषावः, वारिरयिषामः। लिटि तत्रापि क्रीलिटि वारिरयिषाञ्चकार, वारिरयिषाञ्चक्रतुः, वारिरयिषाञ्चक्रुः, वारिरयिषाञ्चकर्थ, वारिरयिषाञ्चक्रतुः, वारिरयिषाञ्चक्र, वारिरयिषाञ्चकार, वारिरयिषाञ्चकर, वारिरयिषाञ्चकृव, वारिरयिषाञ्चकृम। भुविलिटि वारिरयिषां बभूव, वारिरयिषां बभूवतुः, वारिरयिषां बभूवुः, वारिरयिषां बभूविथ, वारिरयिषां बभूवथुः, वारिरयिषां बभूव, वारिरयिषां बभूव, वारिरयिषां बभूविव, वारिरयिषां बभूविम। असिलिटि वारिरयिषामास, वारिरयिषामासतुः, वारिरयिषामासुः, वारिरयिषामासिथ, वारिरयिषामासथुः, वारिरयिषामास, वारिरयिषामास, वारिरयिषामासिव, वारिरयिषामासिम। लुटि वारिरयिषिता, वारिरयिषितारौ, वारिरयिषितारः, वारिरयिषितासि, वारिरयिषितास्थः, वारिरयिषितास्थ, वारिरयिषितास्मि, वारिरयिषितास्वः, वारिरयिषितास्मः। ततः लृटि वारिरयिषिष्यति, वारिरयिषिष्यतः, वारिरयिषिष्यन्ति, वारिरयिषिष्यसि, वारिरयिषिष्यथः, वारिरयिषिष्यथ, वारिरयिषिष्यामि, वारिरयिषिष्यावः, वारिरयिषिष्यामः। लोटि वारिरयिषतु, वारिरयिषतात्, वारिरयिषतां, वारिरयिषन्तु, वारिरयिषतात्, वारिरयिषतं, वारिरयिषत, वारिरयिषाणि, वारिरयिषाव, वारिरयिषाम। लृङि अवारिरयिषत्, अवारिरयिषताम्, अवारिरयिषन्, अवारिरयिषः, अवारिरयिषतम्, अवारिरयिषत, अवारिरयिषम्, अवारिरयिषाव, अवारिरयिषाम। विधिलिङि वारिरयिषेत्, वारिरयिषेतां, वारिरयिषेयुः, वारिरयिषेः, वारिरयिषेतं, वारिरयिषेत, वारिरयिषेयं, वारिरयिषेव, वारिरयिषेम। आशीलिङि वारिरयिष्यात्, वारिरयिष्यास्तां, वारिरयिष्यासुः, वारिरयिष्याः, वारिरयिष्यास्तं, वारिरयिष्यास्त, वारिरयिष्यासं, वारिरयिष्यास्व, वारिरयिष्यास्म। ततः लृङि नैव लुङि अवारिरयिषीत्, अवारिरयिषिष्टाम्, अवारिरयिषिषुः, अवारिरयिषीः, अवारिरयिषिष्टम्, अवारिरयिषिष्ट, अवारिरयिषिषम्, अवारिरयिषिष्व, अवारिरयिषिष्म। लृङि अवारिरयिषिष्यत्, अवारिरयिषिष्यताम्, अवारिरयिषिष्यन्, अवारिरयिषिष्यः, अवारिरयिषिष्यतम्, अवारिरयिषिष्यत, अवारिरयिषिष्यम्, अवारिरयिषिष्याव, अवारिरयिषिष्याम। इमानि अत्र रूपाणि भवन्ति। अग्रे तृतीयस्य एकाचः पक्षे यि इत्येतस्य द्वित्वे सति वारयीष इति अण्यन्तात् सन्नन्तः धातुः भवति। तस्य मूले रूपं दत्तमस्ति वारयीष। रूपाणि वदामः। लटि वारयीषति, वारयीषतः, वारयीषन्ति, वारयीषसि, वारयीषथः, वारयीषथ, वारयीषामि, वारयीषावः, वारयीषामः। लिटि तत्रापि क्रीलिटि वारयीषाञ्चकार, वारयीषाञ्चक्रतुः, वारयीषाञ्चक्रुः, वारयीषाञ्चकर्थ, वारयीषाञ्चक्रतुः, वारयीषाञ्चक्र, वारयीषाञ्चकार, वारयीषाञ्चकर, वारयीषाञ्चकृव, वारयीषाञ्चकृम। भुविलिटि वारयीषां बभूव, वारयीषां बभूवतुः, वारयीषां बभूवुः, वारयीषां बभूविथ, वारयीषां बभूवथुः, वारयीषां बभूव, वारयीषां बभूव, वारयीषां बभूविव, वारयीषां बभूविम। असिलिटि वारयीषामास, वारयीषामासतुः, वारयीषामासुः, वारयीषामासिथ, वारयीषामासथुः, वारयीषामास,
वार ईशामास वार ईशामासिव वार ईशामासिम लुटि वार ईशिता वार ईशितारौ वार ईशितारः वार ईशितासि वार ईशितास्थः वार ईशितास्थ वार ईशितास्मि वार ईशितास्वः वार ईशितास्मः लृटि वार ईशिष्यति वार ईशिष्यतः वार ईशिष्यन्ति वार ईशिष्यसि वार ईशिष्यथः वार ईशिष्यथ वार ईशिष्यामि वार ईशिष्यावः वार ईशिष्यामः लोटि वार ईशतु वार ईशतात् वार ईशन्तु वार ईश वार ईशत्तात् वार ईशतं वार ईशत वार ईशाणि वार ईशाव वार ईशाम लङि अवार ईशत् अवार ईशताम् अवार ईशन् अवार ईशा अवार ईशः अवार ईशत् तम् अवार ईशत अवार ईशम् अवार ईशाव अवार ईशाम ततः विधिनी वार ईशेत् वार ईशेतां वार ईशेयुः वार ईशेः वार ईशेतं वार ईशेत वार ईशेयं वार ईशेव वार ईशेम ततः आशीर्लिङ्गि वार ईष्यात् वार ईष्यास्तां वार ईष्यासुः वार ईष्याः वार ईष्यास्तं वार ईष्यास्त वार ईष्यासं वार ईष्यास्व वार ईष्यास्म ततः अग्रे लुङि अवार ईषीत् अवार ईष्टाम् अवार ईषुः अवार ईषीः अवार ईष्टम् अवार ईष्ट अवार ईशम् अवार ईष्व अवार ईष्म ततः लृङि अवार ईशिष्यत् अवार ईशिष्यताम् अवार ईशिष्यन् अवार ईशिष्यः अवार ईशिष्यतम् अवार ईशिष्यत अवार ईशिष्यम् अवार ईशिष्याव अवार ईशिष्याम इति इमानि अत्र रूपाणि भवन्ति तृतीयस्य एकाचः द्वित्वपक्षे ततः अग्रे किमुच्यमानमस्ति तत् पश्यामः कः विशेषः अस्ति इति कथयति बाढं सिषाधयतीत्यादिरूपत्रयं व्याख्याता कथयति बाढं सिसाधयिषति सिसाधयिषति मूलयुक्तं खलु कथयति बाढम् आख्यातुम् आचक्षाणं प्रेरयितुं वा इच्छति इत्यर्थे णिजादिपूर्वत् कथयति अन्तिकबाढयोर्नेदसाधौ इति साधादेशः तत्र सकारस्य आदेशत्वाभावान्न षत्वं तदाह षत्वं तु नास्ति इति मूलयुक्तं खलु षत्वं तु नास्ति इति समीचीनं तर्हि त्रैरूप्यम् अत्र भवति तानि त्रीणि रूपाणि अपि यानि भवन्ति तानि वयं वदामः सम्यक् आम् तर्हि प्रथमस्य एकाचः द्वित्वपक्षे तु रूपं मूले व्याख्यात्र दत्तमेव अस्ति सिसाधयिषति अन्यद् द्विविधानि रूपाणि तानि नोक्तानि तानि अपि वयम् उक्त्वैव अग्रे तत्र गमिष्यामः तर्हि प्रथमस्य एकाचः पक्षे सिसाधयिष इति खलु धातुः भवति अस्य रूपाणि वदामः तत्र लटि सिसाधयिषति सिसाधयिषतः सिसाधयिषन्ति सिसाधयिषसि सिसाधयिषत्थः सिसाधयिषथ सिसाधयिषामि सिसाधयिषामः सिसाधयिषामः एवं ण्यन्तात् सन्नन्तानि इमानि वयं पठन्तः स्म इत्यपि स्मर्तव्यम् अस्तु ततः अग्रे तत्र लिटि तत्रापि क्रीं लिटि सिसाधयिषाञ्चकार सिसाधयिषाञ्चक्रतुः सिसाधयिषाञ्चक्रुः सिसाधयिषाञ्चकर्थ सिसाधयिषाञ्चक्रतुः सिसाधयिषाञ्चक्र सिसाधयिषाञ्चकार सिसाधयिषाञ्चकर सिसाधयिषाञ्चकृव सिसाधयिषाञ्चकृम ततः भूलिटि
सिसाधयेषां बभूव सिसाधयेषां बभूवतुः सिसाधयेषां बभूवुः सिसाधयेषां बभूविथ सिसाधयेषां बभूवथुः सिसाधयेषां बभूव सिसाधयेषां बभूव सिसाधयेषां बभूविव सिसाधयेषां बभूविम असिडिटी सिसाधयेषामासा सिसाधयेषामासतुः सिसाधयेषामासुः सिसाधयेषामासिथ सिसाधयेषामासतुः सिसाधयेषामासा सिसाधयेषामासा सिसाधयेषामासिव सिसाधयेषामासिम लुटि सिसाधयेषिता सिसाधयेषितारौ सिसाधयेषितारः सिसाधयेषितासि सिसाधयेषितास्थः सिसाधयेषितास्थ सिसाधयेषितास्मि सिसाधयेषितास्वः सिसाधयेषितास्मः लृटि सिसाधयेषिष्यति सिसाधयेषिष्यतः सिसाधयेषिष्यन्ति सिसाधयेषिष्यसि सिसाधयेषिष्यथः सिसाधयेषिष्यथ सिसाधयेषिष्यामि सिसाधयेषिष्यावः सिसाधयेषिष्यामः लोटि सिसाधयेषतु सिसाधयेषतात् सिसाधयेषतां सिसाधयेषन्तु सिसाधयेष सिसाधयेषतात् सिसाधयेषतं सिसाधयेषता सिसाधयेषाणि सिसाधयेषाव सिसाधयेषाम ततः अग्रे लकारः भवति लङ् लकारः असिसाधयेषत् असिसाधयेषताम् असिसाधयेषन् असिसाधयेषः असिसाधयेषतम् असिसाधयेषता असिसाधयेषम् असिसाधयेषाव असिसाधयेषाम विधिलिङ्गि सिसाधयेषेत् सिसाधयेषेतां सिसाधयेषेयुः सिसाधयेषेः सिसाधयेषेतं सिसाधयेषेता सिसाधयेषेयं सिसाधयेषेव सिसाधयेषेम आश्रिलिङ्गि सिसाधयिष्यात् सिसाधयिष्यास्तां सिसाधयिष्यासुः सिसाधयिष्याः सिसाधयिष्यास्तं सिसाधयिष्यास्ता सिसाधयिष्यासं सिसाधयिष्यास्व सिसाधयिष्यास्म ततः लुङि असिसाधयिषीत् असिसाधयिषिष्टाम् असिसाधयिषिषुः असिसाधयिषीः असिसाधयिषिष्टम् असिसाधयिषिष्ट असिसाधयिषिषम् असिसाधयिषिष्व असिसाधयिषिष्म लृङि असिसाधयिषिष्यत् असिसाधयिषिष्यताम् असिसाधयिषिष्यन् असिसाधयिषिष्यः असिसाधयिषिष्यतम् असिसाधयिषिष्यत असिसाधयिषिष्यम् असिसाधयिषिष्याव असिसाधयिषिष्याम समीचीनम् इदानीम् अग्रे द्वितीयस्य एकाचः द्वित्वपक्षे धि इत्यस्य द्वित्वं भवति तस्मिन् पक्षे साधिधयिष इति अण्यन्तात् सन्नन्तः धातुः भवति अस्मिन् पक्षे अपि रूपाणि वदामः तत्र लटि साधिधयिषति साधिधयिषतः साधिधयिषन्ति साधिधयिषसि साधिधयिषथः साधिधयिषथ साधिधयिषामि साधिधयिषावः साधिधयिषामः लिटि क्रीलिटि साधिधयिषाञ्चकार साधिधयिषाञ्चकृतुः साधिधयिषाञ्चक्रुः चकर्थ साधिधयिषाञ्चक्रथुः साधिधयिषाञ्चक्र साधिधयिषाञ्चकार साधिधयिषाञ्चकर साधिधयिषाञ्चकृव साधिधयिषाञ्चकृम भूलिटि साधिधयिषां बभूव साधिधयिषां बभूवतुः साधिधयिषां बभूवुः साधिधयिषां बभूविथ साधिधयिषां बभूवथुः साधिधयिषां बभूव साधिधयिषां बभूव साधिधयिषां बभूविव साधिधयिषां बभूविम असिडिटि साधिधयिषामासा साधिधयिषामासतुः साधिधयिषामासुः साधिधयिषामासिथ साधिधयिषामासतुः साधिधयिषामासा साधिधयिषामासा साधिधयिषामासिव साधिधयिषामासिम लुटि साधिधयिषिता साधिधयिषितारौ साधिधयिषितारः साधिधयिषितासि साधिधयिषितास्थः साधिधयिषितास्थ साधिधयिषितास्मि साधिधयिषितास्वः साधिधयिषितास्मः लृटि साधिधयिषिष्यति साधिधयिषिष्यतः साधिधयिषिष्यन्ति साधिधयिषिष्यसि साधिधयिषिष्यथः साधिधयिषिष्यथ साधिधयिषिष्यामि साधिधयिषिष्यावः साधिधयिषिष्यामः लोटि साधिधयिषतु साधिधयिषतात् साधिधयिषतां साधिधयिषन्तु साधिधयिष साधिधयिषतात् साधिधयिषतं साधिधयिषत साधिधयिषाणि साधिधयिषाव साधिधयिषाम समीचीनम्
अग्रे लकारः भवति लङ् लकारः। लङ् आरभ्य रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अस्माभिः अत्रैव उपसंहृतिं प्रति नीयते। तत्र मङ्गलम् अधुना कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्य अस्य द्वितीयः एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। क्षन्तव्यः प्रत्ययमाला इति प्रकरणस्य द्वितीयः पाठः सम्पन्नः।